ଜୟ ଜଗନ୍ନାଥ ସାଙ୍ଗମାନେ, କେମିତି ଅଛନ୍ତି? ଆଶା କରୁଛି ଭଲରେ ଥିବେ। ତ ଆଜି ହେଉଛି ଦଶହରା। ଦଶହରା ଉପଲକ୍ଷେ ଆପଣମାନଙ୍କୁ ଅନେକ ଅନେକ ଶୁଭେଚ୍ଛା ଓ ଶୁଭକାମନା। ତ ଆଜି ଦଶହରାରେ ଗାଡ଼ି ପୂଜା କରିବା। ଗାଡ଼ି ପୂଜା କେମିତି କରାଯାଏ, ଆପଣଙ୍କୁ ଭିଡ଼ିଓ ଅନୁସାରେ ଦେଖେଇବି। ତ ଚାଲନ୍ତୁ, ଭିଡ଼ିଓଟିକୁ ଷ୍ଟାର୍ଟ କରିବା। ତ ଚାଲନ୍ତୁ, ଫାଷ୍ଟ ଗାଡ଼ି ଧୋଇମା, ତାପରେ ଗାଧା ପାଧା କରିକି ଗାଡ଼ି ପୂଜା ଷ୍ଟାର୍ଟ କରିବା। ଚାଲନ୍ତୁ। ସିଙ୍ଗଲ ଷ୍ଟାଣ୍ଡରେ ରଖିଲା। ତ ଫାଇନାଲି ଗାଡ଼ି ଧୁଆଁ ସରିଲା। ଏବେ ଗାଧା ପାଧା କରିବା, ତାପରେ ଗାଡ଼ି ପୂଜା ଷ୍ଟାର୍ଟ କରିବା। ଚାଲନ୍ତୁ, ଭିଡ଼ିଓଟି କଣ୍ଟିନ୍ୟୁ। ॐ कर्माणि मस्तु शिवायं भवति विष्णुर्विष्णु विष्णु शुक्लं वरधर विष्णुं सजीवन्नं चत्रभुजं प्रसन्नवदं ध्यायोति सर्वविघ्नं भजान्ते सुमति सुकलकल्याणी चं भारतं यत्नजतायोतेतानि व्यपुन्नायं पुनोतिधार्थे विजयदशमी पूजकरणमस्ति सङ्कल्पमस्तेतानिस्य मम यजमानस्य तिन्नथनामति सार्थेतानिश्यं पुन्नायं पुनोतिधार्थे कुशोपुरुषं त्रियायीशं जनदग्नं त्रियायीशं सिन्दूरेभ्यं त्रियायीशं सुप्रकाशं महादीपं समर्पयामि तत्रौधर एतानिभ्यं पुन्नायं पुनोतिधार्तिष्यं दीपं ज्योति परं ब्रह्मं दीपं ज्योति धनार्दनं दीपं हरिते पापं। दीपं ज्योति नमस्ते दानेभ्यं पुन्नायं पुनोति। ॐ सर्वमङ्गल्ये मङ्गल्यं शिव सर्वाधिसाधिके शरणं त्र्यम्बका गौरी नारायणि नमस्तुते। शरणागतदिन्नाथोष्टं परित्राणं परायणि सर्वेष्वार्थहरो देवी दुर्गा देवी नमस्तुते। एतानिभ्यं पुन्नायं पुनोति धारयं सुसोपुरुषं त्रियायीशं जनदग्नं त्रियायीशं सिन्धुरेभ्यं त्रियायीशमिदानिभ्यं पुन्नायं पुनोति धारये। ये कोई आवड़े बीजा है ठहर चलता है। ॐ विष्णु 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 शुक्लं वरधर विष्णु श्रीवन्नमितानिभ्यं पुन्नायं पुनोति धारते। दीपं धूपं गन्धचन्दाय पुष्पाणि समर्पयामि। एतानिभ्यं पुन्नायं पुनोति धार्तिष्यं ऐम्बारकर्माणि मस्तु सुखायं भवतु। ॐ दुर्गायं तव चरणारविन्दिष्यम् अभयं वृदा भवन्तु शुभं भवतु शुभं भवतु शुभायं भवतु। मम जयमानुष्यं तिन्नाथनामदिशार्थे जानवाहनं परिकरण पूजाकरणमस्तु विजयदशमी उपलक्ष्ये पूजाकरणमस्तु संकल्पमस्तु शुभायं भवतेतानिश्यं मम देवताभ्यं स्थान देवताभ्य नमः। स्थान देवतायं दीपं समर्पयामि। ॐ स्थान देवतायं दीपं समर्पयामि। स्थान देवतायं धूपं समर्पयामि। स्थान देवतायं दीपं धूपं नैवेद्यार्थे बदल दियो नैवेद्यार्थे आचमनायं परे पत्र पत्र कोण आणছে खाली पत्र कोण ପତ୍ର ନାହିଁ। ଖାଲି ପତ୍ର ଥିଲା ଯେ ପତ୍ର ଦିଅ। ପତ୍ର ଥିଲା ସେଟା ନା। ନେ। ଗୋଟେ ଖଣ୍ଡ ଟିକେ। ॐ स्थान देवताभ्यं दीपं धूपं नैवेद्यार्थे आशमनायं वरेसुधा। ॐ स्थान देवताभ्यो इष्टदेवताभ्यो इष्टदेवताभ्यं तम सातमणि आवरा। ॐ इष्टदेवताभ्यं सातमणिदेव्येभ्य सातमणिदेव्येभ्यं दीपं समर्पयामि। सातमणिदेव्येभ्यं धूपं समर्पयामि। सातमणिदेव्येभ्यं गन्धचन्दाय पुष्पाणि समर्पयामि। सातमणिदेव्येभ्य नैवेद्यार्थे आचमनायं वरेसुधा। ॐ पुन्नायं पुनोति धार्तिष्यं सर्वमङ्गल्य मङ्गल्यमिदानिभ्यं पुन्नायं पुनोति धार्ते सकलमनवञ्चितम् अभयमृदा भवन्त्येतानिभ्यं तान् देवताभ्यम् इष्टदेवताभ्यं कुलदेवताभ्यं ग्रामदेवताभ्य नमः। ग्रामदेवतायं दीपं समर्पयामि। ग्रामदेवतायं धूपं समर्पयामि। ग्रामदेवताभ्यं गन्धचन्दाय पुष्पाणि समर्पयामि। ग्रामदेवताभ्यं नैवेद्यार्थे आचमनायं वरेसुधा। एतानिभ्यं पुन्नायं पुनोति धार्तेष्यं सर्वपापभ्यं घयोरस्तु। दुर्गादेवताभ्यं गन्धचन्दाय पुष्पाणि समर्पयामि। पुन्नायं पुनोति धार्तिष्यं दीपं धूपं पुष्पाणि समर्पयामि। एतानिभ्यं पुन्नायं पुनोति धार्ते गन्धद्वारं द्रादृशमितानिभ्यं गन्धचन्द्राय पुष्पाणि समर्पयामि। सर्वपापभ्यं घयोरस्तु शुभायं भवतु। गन्धचन्द्रायं सिन्दूरेभ्यं समर्पयामि। एतानिभ्यं पुन्नायं पुनोति धार्ते कुशोपुरुषं क्रियायि समितानिभ्यं जन्वास सकलमनवञ्चितम् अभयमृदा भवन्त्येतानिभ्यं पुन्नायं पुनोति धार्ते दीपं धूपं गन्धचन्द्राय पुष्पाणि समर्पयामि। सर्वपाप सर्वरोग सर्वक्लेश हरदेवी एतानिभ्यं पुन्नायं पुनोति धार्ते मम यजमानस्य जानवाहनं परिक्रमार्थे व्यवसाय वाणिज्यक्षेत्रार्थे शुभं फलप्राप्तस्तु। शुभं भवतु शुभं भवतु शुभायं भवतु। ॐ दीपं समर्पयामि धूपं समर्पयामि गन्धचन्द्राय पुष्पाणि समर्पयामि। तव चरणारविन्दिष्यं गन्धद्वारं द्रादृशमिदानिभ्यं सर्वपापभ्यं घयोरस्तु। दीपं धूपं गन्धचन्द्राय पुष्पाणि समर्पयामि। सर्वपाप सर्वरोग सर्वक्लेश हरदेवी दातारविन्दिष्यं मृदा भवन्तु। एतानिभ्यं पुन्नायं पुनोति धार्ते देवता पूजाक्रमस्ते आवनहर्ते आवहन्न जनामि न जनामि तवर्चना पिताचैव न जनामि क्षमस्व परमेश्वर। गतो पापगतो दुःखगतो दारिद्र्यमेव तः आगतो सुखसम्पत्ति पुण्योचोतपदर्शनाथ मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरं तत्पूजितजन्मयो देवी परिपन्नं तदस्तु मे। यदक्षरं परिवष्ट मातृनिर्भवते यदि वा शुद्धमुदितो मम यजमानस्य न विद्यते। एतानिभ्यं पुन्नायं पुनोसीधार्थे एतानिभ्यं सर्वेभ्यो देवताभ्य नमः। वायुदेवताभ्य नमः। सूर्यदेवताभ्य नमः। पृथिवीदेवताभ्य नमः। सर्वेभ्यो देवेभ्यं पुष्पं समर्पयामि। सर्वेभ्यो देवेभ्यं धूपं समर्पयामि। सर्वेभ्यो देवेभ्यं गन्धचन्द्राय पुष्पाणि समर्पयामि। एतानिश्य मम यजमानस्य आउपण पूजा गरिबस्या हो कि होइन? ତମେ ଯେତେବେଳେ ସମାନ। ସେଟା କରିବା ପୂଜା। କାଳିଆର ଯୋଗାଡ଼ କର, ସବୁ ରେଡ଼ି କର, ସବୁ ସଜେଇ ଦେବ ତ ଆଉ। ସଜେଇ ଦେଖିବି ନା ଫୋନ୍ କରି। ସଜେଇକି ଡାକିଦେବ। ଆର ଏମିତି କରୁ କରୁ ତ ନାୟಂ ନାୟମ ଧାତି। रक्तभस्रामि शरविन्दं विरजलभसद्रोतन्मकरकुण्डलहारभूषां दिव्यायं धौजितश्वस्हस्तस्तरक्तभ्रावं चरणी भवति परेषां सिंहस्ताशस्यकरमर्कट्यं प्रकटं तुमिः भुज शङ्खचक्रगदापाणितानिभ्यं पुन्नायं पुनोतीधार्थे अभयं वरदा भवन्तेतानिभ्यं गन्धद्वारं द्रादृशमिधानिभ्यं पुन्नायं पुनोतीधार्थे सर्वभ्यो नजरार्थे शुभं भवतु, शुभं भवतु, शिवायं भवतु। पुन्नायं पुनोतीधार्तिष्यं पुरुषं प्रियायीशं एतानिभ्यं पुन्नायं पुनोतीधार्तिष्य सर्वविघ्नमस्तु, शुभायं भवतु। सर्वमङ्गल्ये मङ्गल्ये शिव सर्वाधिसाधिके शरणं त्र्यम्बिका गौरी नारायणी नमस्तुते। शरणागतदिन्नाथवश्यं परित्राणं परायणी सर्वेश्वार्थहरो दुर्गादेवी नमस्तुते। एतानिभ्यं पुन्नायं पुनोतीधार्थे या देवी सर्वभूतेषु मातृरूपेण संसिता नमस्तस्यै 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 नमो नमः। ॐ भूतप्रेतपिशाचार्थे अभयं वरदा भवन्तु सर्वभ्यरक्षणकारी मा दुर्गा तव चरणारविन्दे पुरुषं त्रियायि समेतानिभ्यं सर्वभ्य पापमूर्ति एदानिश्यं सर्वभ्य खेगर्तस्ते अभयं वरदा भवन्तु। शुभं भवतु, शुभं भवतु, शिवायं भवतु। दीपं धूपं पुष्पाणि समर्पयामि सर्वपापभ्यं खयोरस्तु एदानिभ्यं पुन्नायं पुण्यतीधार्थे। ॐ सन्ताकारं भुजगशयनं पद्मनाभं सुरेशमिदानिभ्यं पुन्नायं पुण्यतीधार्तिष्यं पुरुषं त्रियायुषं अपग एदानिभ्यं पुन्नायं पुण्यतीधार्थे सकलबाधामुक्तार्थे अभयं वरदा भवन्तु सर्वरोग सर्वक्लेश सर्वपापहरदेवी एतानिष्यं दुर्गादेव्यभ्यं पूजाकरणमस्तेतानिभ्यं मम यजमानस्य व्यवसाय वाणिज्यक्षेत्रार्थे शुभफलप्राप्तिरस्तु। पूर्व पश्चिम उत्तर दक्षिणे चार दिग्गतेजानवाहनार्थे अभयं वरदा भवन्तु सर्वसंरक्षणार्थे शुभं भवतु, शुभं भवतु, शिवायं भवतु। दीपं धूपं नैवेद्यार्थे आचमनायं परे गात्यासुरा अभयं वरदा भवन्तेदानिश्यं पुन्नायं मोतीधार्थे सर्वपापभ्यं घोरस्तु। शुभं भवतु, शुभं भवतु, शिवायं भवतु। थोड़ा भोगटी करो बोल रही हो ରଖିଦି ତ ଏସବୁ ତୁଲି ମିଶେଇ ଦରକାର। ଏଇଟା ହେଇଗଲା, ପାଣି ଛଡ଼ା ଏସବୁ ରେଡ଼ି କରିଦେଇ ଚୂଡ଼ା ଆଉ। ॐ पुन्नायं पुन्नायं नोतीधार्तिष्यं दीपं धूपं नैवेद्यार्थे आचमनायं परेशुरा सर्वेभ्यो देवताभ्यं तव चरणारविन्देषु पूजामस्तङ्कल्पमस्तु। शुभं भवतु, शुभं भवतु, शुभायं भवतु। आलती करिया एतानिभ्यं पुन्नायं नोतीधार्थे पुरुषं क्रियायुषमिदानिश्यं पुन्नायं पुनोतीधार्थे सकलमनवञ्चितम् अभयं वरदा भवन्तु सर्वपाप सर्वरोग मम यजमानस्य सकलमनवञ्चितं पूर्णकुरे महामाय दुर्गा ग्रामदेवतेभ्यं चरणारविन्दे। ଏସବୁ ଲେମ୍ବୁ ବାନ୍ଧିବ।